रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळम्। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम्। रं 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 राजयोगं सकलशुभनिधिं सप्तभेताळं भेद्यम्। रं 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 राक्षसां तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम्। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम्। खं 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 कल्पवृक्षं मणिमयमकुटं मायामायास्वरूपम्। खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम्। इं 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 सिद्धियोगं नतजवसदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्याप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम्। सं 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 सत्यगीतं सकलमुनिनुतां शास्त्रसम्पत्करीयम्। सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम्। सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम्। हं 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 अन्तरात्मं रविशशिनयं रम्यगम्भीरभीमम्। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमां कराळम्। हं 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 हंसहंसं सकलदिशयशं రామదూతం నమామి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.